अभ्यासपुस्तकस्य 18 अभ्यासे भवतां स्वागतम्। अधुना चतुर्थस्य भागस्य आरम्भः भवति। अस्मिन् अभ्यासे वयं क्तवतु प्रत्ययं पठामः। क्तवतु प्रत्ययस्य सर्वदा कर्तरि भूतकाले च प्रयोगः भवति। उदाहरणार्थम् अधोलिखितानि वाक्यानि ध्यानेन पश्यन्तु। कर्मकरः कार्यं कृतवान्, पुत्रः मातरं स्मृतवान्, धनिकः वायुयानं क्रीतवान्, छात्रः पुरस्कारं प्राप्तवान्। एतेषु वाक्येषु कृतवान्, स्मृतवान्, क्रीतवान्, प्राप्तवान् इत्यादीनि पदानि पश्यन्ति खलु। एतानि पुल्लिङ्गे एकवचने च सन्ति। एतेषां क्रमशः किया, याद किया, खरीदा, प्राप्त किया इति अर्थाः भवन्ति हिन्द्याम्। वाक्यानाम् अर्थं ज्ञात्वा वयं जानीमः यत् एतानि पदानि भूतकाले सन्ति। एतेषु पदेषु भूतकालार्थे यः प्रत्ययः योजितः अस्ति सः क्तवतु प्रत्ययः अस्ति। पदेषु तवान्, तवान् इति यः भागः दृश्यते सः एव क्तवतु प्रत्ययः अस्ति। क्तवतु इति प्रत्ययः धातोः भवति। उदाहरणार्थम् एतानि एव पदानि पश्यामः। एतेषु पदेषु क्रमशः कृ, स्मृ, क्री, प्राप् इति एते धातवः सन्ति। एतेभ्यः धातुभ्यः अत्र क्तवतु प्रत्ययः कृतः। क्तवतु प्रत्ययस्य ककारस्य उकारस्य च ग्रहणं न भवति। अर्थात् तवत् इति एतावानेव भागः रूपेषु श्रूयते। मेलनेन कृतवत्, स्मृतवत्, क्रीतवत्, प्राप्तवत् इति एते मूलशब्दाः भवन्ति। एते मूलशब्दाः त्रिषु लिङ्गेषु अपि समानाः भवन्ति। पुल्लिङ्गे वत् इत्यस्य स्थाने वान् इति भवति। अधुना धातुना सह योजनेन कृ, तवान्, कृतवान्, स्मृ, तवान्, स्मृतवान्, क्री, तवान्, क्रीतवान्, प्राप्, तवान्, प्राप्तवान् इति एतानि पदानि भवन्ति। पुल्लिङ्गे क्तवतु प्रत्ययान्तशब्दानां रूपाणि भवत् शब्दवत् भवन्ति। स्मरन्ति खलु? भवान्, भवन्तौ, भवन्तः इत्यादीनि भवत् शब्दस्य रूपाणि। एवमेव अभ्यासार्थम् एकस्य क्तवतु प्रत्ययान्तस्य रूपाणि पश्यन्तु। अहं भवत् शब्दवत् कृतवत् इति क्तवतु प्रत्ययान्तस्य शब्दस्य रूपाणि लिखामि। ध्यानेन पश्यन्तु, स्मरन्तु च। कृतवान्, कृतवन्तौ, कृतवन्तः इति प्रथमा विभक्तिः। हे कृतवान्, हे कृतवन्तौ, हे कृतवन्तः इति सम्बोधनप्रथमा। कृतवन्तं, कृतवन्तौ, कृतवतः इति द्वितीया। कृतवता, कृतवद्भ्यां, कृतवद्भिः इति तृतीया। कृतवते, कृतवद्भ्यां, कृतवद्भ्यः इति चतुर्थी। कृतवतः, कृतवद्भ्यां, कृतवद्भ्यः इति पञ्चमी। कृतवतः, कृतवतोः, कृतवताम् इति षष्ठी। कृतवति, कृतवतोः, कृतवत्सु इति च सप्तमी विभक्तिः भवति। एवमेव सर्वेषां क्तवतु प्रत्ययान्तानां पुल्लिङ्गशब्दानां रूपाणि भवन्ति। अधुना कृतवत् इति
क्तवतु प्रत्ययान्तस्य शब्दस्य स्त्रीलिङ्गे अपि रूपाणि पश्यामः। अत्र स्त्रीलिङ्गे नदीशब्दवत् रूपाणि भवन्ति, यथा कृतवती, कृतवत्यौ, कृतवत्यः इति प्रथमा विभक्तिः। हे कृतवती, हे कृतवत्यौ, हे कृतवत्यः इति सम्बोधनप्रथमा। कृतवतीं, कृतवत्यौ, कृतवतीः इति द्वितीया। कृतवत्या, कृतवतीभ्यां, कृतवतीभिः इति तृतीया। कृतवत्यै, कृतवतीभ्यां, कृतवतीभ्यः इति चतुर्थी। कृतवत्याः, कृतवतीभ्यां, कृतवतीभ्यः इति पञ्चमी। कृतवत्याः, कृतवत्योः, कृतवतीनाम् इति षष्ठी। कृतवत्यां, कृतवत्योः, कृतवतीषु इति च सप्तमी विभक्तिः भवति। एवमेव सर्वेषां क्तवतु प्रत्ययान्तानां स्त्रीलिङ्गशब्दानां रूपाणि भवन्ति। इदानीं कृतवत् इति क्तवतु प्रत्ययान्तस्य शब्दस्य नपुंसकलिङ्गे अपि रूपाणि पश्यामः। अत्र नपुंसकलिङ्गे जगत् शब्दवत् रूपाणि भवन्ति, यथा कृतवत्, कृतवती, कृतवन्ति इति प्रथमा विभक्तिः। हे कृतवत्, हे कृतवती, हे कृतवन्ति इति सम्बोधनप्रथमा। कृतवत्, कृतवती, कृतवन्ति इति द्वितीया विभक्तिः प्रथमा विभक्तिवत् एव भवति। तृतीया विभक्तितः आरभ्य अन्यानि सर्वाणि रूपाणि यथा पुल्लिङ्गे भवन्ति तथैव भवन्ति। अस्तु, क्तवतु प्रत्ययान्तानां पदानां स्वरूपं वयं किञ्चित् ज्ञातवन्तः। अधुना इतोपि एकः विषयः अस्माभिः ज्ञातव्यः अस्ति। क्तवतु प्रत्ययान्तस्य त्रिषु अपि पुरुषेषु रूपं समानम् एव भवति, यथा सः दृष्टवान् इति प्रथमपुरुषे, त्वं दृष्टवान् इति मध्यमपुरुषे, अहं दृष्टवान् इति च उत्तमपुरुषे भवति। एवमेव स्त्रीलिङ्गे पुल्लिङ्गे चापि भवति। अधुना अत्र पश्यन्तु, प्रवेशः स्वमित्रम् अशोकं प्रति एकं पत्रं लिखति। अस्मिन् पत्रे एका कथा अस्ति, पठामः। 25 आदर्शनगरं, जालन्धरतः 15 दिनाङ्कः, तृतीयमासः, 14,2000 वर्षम्। प्रियमित्र अशोक, नमो नमः। गतरात्रौ अहम् एकां त्यागभावनापूर्णां कथां पठितवान्। तां कथाम् अहम् अत्र लिखामि। राजा जीमूतवाहनः धर्मपुरे राज्यं कृतवान्। एकदा सः कस्याश्चित् स्त्रियाः विलापं श्रुतवान्। परिज्ञातं यत् सा गरुडस्य आहाराय स्वपुत्रम् आनीतवती। राजा तस्य रक्षायै वचनं दत्तवान्। सः स्वशरीरं गरुडाय अर्पितवान्। यदा गरुडः वामभागं खादितवान्, राजा दक्षिणभागम् अपि प्रस्तुतवान्। तस्य धैर्यं दृष्ट्वा, सत्यं ज्ञात्वा गरुडः पश्चात्तापं कृतवान्। स पातालात् अमृतम् आनीय राजानं पुनः जीवितवान्। तद्दिनात् च सर्पभक्षणं त्यक्तवान्। धन्यः प्रातः स्मरणीयः एषः जीमूतवाहनः। आशासे भवानपि काञ्चित् प्रेरणाप्रदां कथाम् उत्तरे लेखिष्यति। मातृपितृचरणयोः प्रणामाः। तव अभिन्नहृदयः प्रवेशः। अस्मिन् पत्रे स्थूलपदानि ध्यानेन पश्यन्तु। अत्र क्तवतु प्रत्ययस्य प्रयोगः कर्तृवाच्ये लङ्लकारस्य स्थाने कृतः,
अतः लङ्लकारस्य रूपस्य समक्षं क्तवतु प्रत्ययान्तं रूपं लिखामः। उदाहरणार्थम् अपठम् इति पठ इति धातोः लङ्लकाररूपं वर्तते। पठ धातोः क्तवतु प्रत्ययान्तरूपं भवति पठितवान् इति। अस्मिन् लेखे प्रथमे वाक्ये वर्तते खलु पठितवान् इति पदम्। अधुना ज्ञातं किल अपठम् इति लङ्लकारस्य स्थाने पठितवान् इति क्तवतु प्रत्ययान्तस्य प्रयोगः कृतः इति। एवमेव पत्रे विद्यमानानाम् अन्येषां स्थूलपदानाम् अपि लङ्लकारस्वरूपं पश्यामः। लङ्लकारस्य रूपाणि तेषां क्तवतु प्रत्ययान्तरूपाणि च। अकरोत् इत्यस्य कृतवान् इति, अशृणोत् इत्यस्य श्रुतवान् इति, आनयत् इत्यस्य आनीतवती इति, अददात् इत्यस्य दत्तवान् इति, आर्पयत् इत्यस्य अर्पितवान् इति, अखादत् इत्यस्य खादितवान् इति, प्रास्तौत् इत्यस्य प्रस्तुतवान् इति, अजीवत् इत्यस्य जीवितवान् इति, अत्यजत् इत्यस्य त्यक्तवान् इति। एवं प्रकारेण लङ्लकारस्य क्तवतु प्रत्ययान्तरूपाणि भवन्ति। अधुना अत्र पुल्लिङ्गे एकवचनरूपाणि सन्ति, तेषां बहुवचने परिवर्तनं कुर्वन्तु। पठितवान् इति प्रथमाविभक्ति एकवचने वर्तते। अस्य प्रथमाविभक्ति बहुवचने पठितवन्तः इति भवति। एवमेव कृतवान् इति प्रथमा एकवचने वर्तते। अस्य प्रथमाविभक्ति बहुवचनं भवति कृतवन्तः इति। अग्रे अपि एवमेव हसितवान् हसितवन्तः, त्यक्तवान् त्यक्तवन्तः, दत्तवान् दत्तवन्तः, आनीतवान् आनीतवन्तः, खादितवान् खादितवन्तः, जीवितवान् जीवितवन्तः, श्रुतवान् श्रुतवन्तः इत्यादीनि एकवचन बहुवचनरूपाणि भवन्ति। अधुना अत्र पुल्लिङ्गे वाक्यानि सन्ति, तेषां वाक्यानां स्त्रीलिङ्गे परिवर्तनं कुर्मः। उदाहरणार्थम् पिता कथितवान्। क्तवतु प्रत्ययान्तं पदं वर्तते कथितवान् इति। स्त्रीलिङ्गे कथितवती इति भवति। माता कथितवती इति वाक्यं स्त्रीलिङ्गे भवति। कथितवान् कथितवती। अध्यापकः अधीतवान्। अधीतवान् इति क्तवतु प्रत्ययान्तं पदं पुल्लिङ्गे वर्तते। स्त्रीलिङ्गे रूपं भवति अधीतवती इति। अध्यापिका अधीतवती इति वाक्यं स्त्रीलिङ्गे भवति। अधीतवान् अधीतवती। युवकः हसितवान्। हसितवान् इति क्तवतु प्रत्ययान्तं पदं भवति। हसितवती इति स्त्रीलिङ्गे भवति। युवती हसितवती इति वाक्यं स्त्रीलिङ्गे भवति। हसितवान् हसितवती। मातुलः निवेदितवान्। निवेदितवान् इति क्तवतु प्रत्ययान्तस्य पुल्लिङ्गे रूपम्। निवेदितवती इति क्तवतु प्रत्ययान्तस्य स्त्रीलिङ्गे रूपम्। मातुलानि निवेदितवती इति वाक्यं स्त्रीलिङ्गे भवति। निवेदितवान् निवेदितवती। छात्रः पृष्टवान्। पृष्टवान् इति क्तवतु प्रत्ययान्तं पदं वर्तते। पृष्टवती इति स्त्रीलिङ्गे वर्तते। छात्रा पृष्टवती इति वाक्यं स्त्रीलिङ्गे भवति। पृष्टवान् पृष्टवती। पितामहः पूजितवान्। पूजितवान् इति पुल्लिङ्गे क्तवतु प्रत्ययान्तं रूपम्। पूजितवती इति स्त्रीलिङ्गे भवति। पितामही पूजितवती इति वाक्यं स्त्रीलिङ्गे भवति।
पूजितवान् पूजितवती। भ्राता श्रुतवान् श्रुतवान् इति क्तवतु प्रत्ययान्तं पुल्लिङ्गं पदम्। श्रुतवती इति क्तवतु स्त्रीप्रत्ययान्तस्य स्त्रीलिङ्गं पदम्। भगिनी श्रुतवती इति वाक्यं स्त्रीलिङ्गे भवति। श्रुतवान् श्रुतवती। राजा परित्यक्तवान् परित्यक्तवान् इति क्तवतु प्रत्ययान्तं पुल्लिङ्गपदम्। परित्यक्तवती इति क्तवतु प्रत्ययान्तं स्त्रीलिङ्गरूपम्। राज्ञी परित्यक्तवती इति वाक्यं स्त्रीलिङ्गे भवति। परित्यक्तवान् परित्यक्तवती इति। एवं प्रकारेण पुल्लिङ्गे स्त्रीलिङ्गे च क्तवतु प्रत्ययान्तानां शब्दानां परिवर्तनस्य अभ्यासः करणीयः। ह्यः सुखदायाः अष्टमं जन्मदिनम् आसीत्। तस्यै अनेके उपहाराः दत्ताः। बान्धवाः मित्राणि च किं किम् आनीतवन्तः इति ज्ञातुं मञ्जूषायाः उचितं क्रियापदं विचित्य वाक्यानि पूरयामः। मञ्जूषायां दत्तवान्, आनीतवती, क्रीतवान्, आनीतवन्तौ, दत्तवन्तः, दत्तवन्तौ, आनीतवान्, स्वीकृतवती, आनीतवन्ती इति एतानि क्तवतु प्रत्ययान्तपदानि सन्ति। उदाहरणाय पिता सुखदायै द्विचक्रिकां क्रीतवान्। अत्र मञ्जूषातः क्रीतवान् इति पदं पूरितम्। एवमेव अग्रे विद्यमानानि रिक्तस्थानानि अपि पूरयामः। प्रथमम् अस्ति माता वस्त्राणि। अस्मिन् रिक्तस्थाने किं भवति? पश्यन्तु, माता इति स्त्रीलिङ्गे वर्तते। अतः मञ्जूषायां विद्यमानेषु पदेषु स्त्रीलिङ्गे विद्यमानं पदं किम्? दत्तवान् इति पुल्लिङ्गे वर्तते। आनीतवती इति पदं स्त्रीलिङ्गे वर्तते। अतः एतत् रिक्तस्थाने पूरयामः। माता वस्त्राणि आनीतवती इति वाक्यं भवति। मित्राणि तस्यै शिक्षाप्रदक्रीडकानि इति अस्ति अग्रिमं वाक्यम्। मित्राणि इति पदं नपुंसकलिङ्गे बहुवचने वर्तते। अत्र विद्यमानेषु पदेषु नपुंसकलिङ्गे बहुवचने विद्यमानं पदं किम्? आनीतवन्ती इति खलु। मित्राणि तस्यै शिक्षाप्रदक्रीडकानि आनीतवन्ती इति वाक्यं भवति। सुखदा नीरजायाः पुस्तकानि इत्यादि अस्ति अग्रिमं वाक्यम्। सुखदा इति स्त्रीलिङ्गे वर्तते। अतः मञ्जूषातः स्वीकृतवती इति स्त्रीलिङ्गपदम् एव रिक्तस्थाने पूरयामः। सुखदा नीरजायाः पुस्तकानि स्वीकृतवती इति वाक्यं भवति। अग्रिमं वाक्यं पश्यन्तु। मनीषः सर्पसोपानम् इति खेलम् इति। मनीषः इति पुल्लिङ्गे एकवचने वर्तते। अतः आनीतवान् इति पुल्लिङ्गे एकवचने विद्यमानं पदं रिक्तस्थाने भवति। मनीषः सर्पसोपानम् इति खेलम् आनीतवान्। मातुलौ पठनाय आसन्दिकामञ्चौ इत्यादि। मातुलौ इति पुल्लिङ्गे द्विवचने वर्तते। अतः दत्तवन्तौ इति रिक्तस्थाने आगच्छति। मातुलौ पठनाय आसन्दिकामञ्चौ दत्तवन्तौ इति वाक्यं भवति। पितामहः रूप्यकाणां 500 इति अस्ति अग्रिमं वाक्यम्। पितामहः इति पुल्लिङ्गे एकवचने वर्तते। अतः दत्तवान् इति रिक्तस्थाने आगच्छति। पितामहः रूप्यकाणां 500 दत्तवान् इति वाक्यं भवति। अग्रिमं वाक्यम् अस्ति मातामही मातामहः च मौक्तिकमालाम् इत्यादि। मातामही
मातामहः च इति द्वौ स्तः खलु, अतः पुल्लिङ्गद्विवचनं दत्तवन्तौ इति पदं रिक्तस्थाने आगच्छति। मातामही मातामहः च मौक्तिकमालां दत्तवन्तौ इति वाक्यं भवति। भ्रातरः मिलित्वा हार्मोनियम् इति वाद्ययन्त्रम् इति अस्ति अन्तिमं वाक्यं। भ्रातरः इति पदं पुल्लिङ्गे प्रथमा बहुवचने च अस्ति, अतः दत्तवन्तः इति पदं रिक्तस्थाने आगच्छति। भ्रातरः मिलित्वा हार्मोनियम् इति वाद्ययन्त्रं दत्तवन्तः इति वाक्यं भवति। मित्राणि, गते भागे वयं क्तप्रत्ययस्य विषये पठितवन्तः। अस्मिन् भागे वयं क्तवतु प्रत्ययस्य विषये अपि ज्ञातवन्तः। तर्हि अधुना अहम् अत्र क्तवतु प्रत्ययम् उपयुज्य काश्चन प्रश्नान् लिखामि। भवन्तः एतेषां प्रश्नानाम् उत्तरं क्तप्रत्ययस्य प्रयोगं कृत्वा लिखन्तु। उदाहरणार्थं यथा त्वम् अद्य किं पठितवान्? अस्मिन् वाक्ये क्तवतु प्रत्ययान्तं पदं वर्तते पठितवान् इति। अत्र क्तवतु प्रत्ययः पठ धातोः कृतः अस्ति। एतत् पुल्लिङ्गे प्रथमा एकवचने वर्तते। अधुना पठ धातोः क्तप्रत्ययं योजयित्वा कः शब्दः भवति इति वदन्तु। पठिता इति शब्दः भवति। स्मरन्तु, क्तप्रत्ययः कर्मणि भवति खलु, अतः परिवर्तितं वाक्यम् अपि कर्मणि एव भवति। कर्मणि वाक्ये कर्ता तृतीया विभक्तौ भवति। प्रश्ने कर्ता त्वम् इति अस्ति, उत्तरे तु एतस्य स्थाने अस्मद् शब्दस्य प्रयोगः भवति। अस्मद् शब्दस्य तृतीया विभक्तौ मया इति रूपं भवति। अधुना वाक्यं भवति मया अद्य भर्तृहरिपद्यानि पठितानि। अत्र पद्यानि इति नपुंसकलिङ्गे बहुवचने वर्तते, अतः उत्तरे अपि पठिता इति क्तान्तस्य शब्दस्य नपुंसकलिङ्गस्य बहुवचनस्य पठितानि इति पदम् आगच्छति। एवमेव अधुना अग्रिमाणां प्रश्नानाम् उत्तराणि अपि लिखामः। प्रथमः प्रश्नः अस्ति, राधा किं क्रीतवती इति। अत्र क्तवतु प्रत्ययान्तं पदं किं वर्तते? क्रीतवती इति। अस्य क्तान्तः शब्दः कः भवति? क्रीत इति। क्तप्रत्ययः कर्मणि खलु भवति, अतः वाक्यं कर्मणि भवति। कर्मणि कर्तृपदं कस्यां विभक्तौ भवति? तृतीया विभक्तौ। अत्र कर्तृपदं किं वर्तते? राधा इति। एतस्य तृतीया विभक्तौ किं रूपं भवति? राधया इति। अतः राधया लेखनी क्रीता इति उत्तरं भवति। लेखनी इति स्त्रीलिङ्गे अस्ति, अतः क्तान्तं पदम् अपि स्त्रीलिङ्गे एव भवति, क्रीता इति। पाकशालायां सूदः किं पक्ववान् इति अस्ति अग्रिमः प्रश्नः। पक्ववान् इति क्तवतु प्रत्ययान्तं पदम्। पुल्लिङ्गे क्तान्तं पदं भवति पक्वः इति। सूदः इति कर्तृपदम्। एतस्य तृतीया विभक्तौ सूदेन इति भवति। पाकशालायां सूदेन सूपः पक्वः इति उत्तरं भवति। देशं कः आक्रान्तवान् इति अस्ति अग्रिमः प्रश्नः। आक्रान्तवान् इति क्तवतु प्रत्ययान्तम्। आक्रान्त इति क्तान्तं भवति। आङ्ग्लेयैः देशः आक्रान्तः इति उत्तरं भवति। अग्रिमः प्रश्नः, गरुडः किं त्यक्तवान् इति। त्यक्तवान् इति क्तवतु प्रत्ययान्तं पदम्। त्यक्तम् इति क्तान्तम्। गरुडेन सर्पभक्षणं त्यक्तम्
इति उत्तरं भवति। देशभक्तः कस्मै प्रतिज्ञातवान् इति अग्रिमः प्रश्नः। प्रतिज्ञातवान् इति क्तवतु प्रत्ययान्तं पदम्। प्रतिज्ञातम् इति क्तान्तम्। देशभक्तेन देशाय प्रतिज्ञातम् इति उत्तरं भवति। प्रश्नः अस्ति, बलिः ब्राह्मणाय किं समर्पितवान्? समर्पितवान् इति क्तवतु प्रत्ययान्तं पदम्। समर्पिता इति क्तान्तं पदं स्त्रीलिङ्गे। बलिना ब्राह्मणाय वसुधा समर्पिता इति उत्तरं भवति। रामायणं कः लिखितवान् इति अस्ति अग्रिमः प्रश्नः। लिखितवान् इति क्तवतु प्रत्ययान्तं पदम्। लिखितम् इति क्तान्तं भवति। रामायणं वाल्मीकिना लिखितम् इति उत्तरं भवति। महर्षिः व्यासः किं रचितवान् इति अस्ति अन्तिमः प्रश्नः। रचितवान् इति क्तवतु प्रत्ययान्तम्। रचितम् इति क्तान्तम्। महर्षिणा व्यासेन महाभारतं रचितम् इति उत्तरं भवति। समीचीनम्। अधुना वयं क्तवतु प्रत्ययस्य विषये यत् यत् पठितवन्तः तत् एकवारं स्मरामः। क्तवतु इति प्रत्ययः धातोः भवति। क्तवतु इति प्रत्यये ककारः, अन्ते विद्यमानः उकारश्च गच्छति। तवत् इत्येव भवति। क्तवतु प्रत्ययः सर्वदा भूतकाले भवति। क्तवतु प्रत्ययान्तस्य प्रयोगे कर्ता सर्वदा प्रथमा विभक्तौ एव भवति। अर्थात् क्तवतु प्रत्ययः कर्तरि भवति। कर्ता यस्मिन् लिङ्गे भवति क्तवतु प्रत्ययान्तपदमपि तस्मिन्नेव लिङ्गे भवति। वचनं विभक्तिः च अपि कर्तृवत् भवतः। क्तवतु प्रत्ययान्तानि पदानि पुल्लिङ्गे, स्त्रीलिङ्गे, नपुंसकलिङ्गे च भवन्ति। क्तवतु प्रत्ययान्तानां पदानां पुल्लिङ्गशब्दरूपाणि भवत् शब्दवत् भवन्ति। स्त्रीलिङ्गशब्दरूपाणि नदीशब्दवत् भवन्ति। नपुंसकलिङ्गे शब्दरूपाणि जगत् शब्दवत् भवन्ति। मित्राणि, एवं प्रकारेण वयम् अस्मिन् भागे क्तवतु प्रत्ययस्य विषये पठितवन्तः। एषः चतुर्थः भागः अत्र समाप्तः भवति। 18 अभ्यासः अपि अत्र समाप्तः भवति। मिलामः अग्रिमे भागे। धन्यवादः।